ॐ श्रीमात्रे नमः श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्रम् ध्यानं वन्दे पद्मकरां प्रसन्नवदनाम् सौभाग्यदां भाग्यदां हस्ताभ्यामबय प्रदाम माणिगणाइ हि नानाविदाइ हि भूषिताम बक्ताबीष्ट प्रदाम हरि ब्रह्मादि विसेविताम पाश्वे पंकज शंकपद माणिदिविहि सदा सदाशक्तिबिहि सरसिजनयनी सरोजहस्ते धवळतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोग्ने त्रिभुवनभूतिकरी प्रसीद मह्यम् ओम् प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधाम् धन्यां हिरण्ययीं लक्ष्मीं नित्यपुष्टां विभावरीं अदितिं च दीतिं दीप्तां वसुधां वसुदारिणीं नमामि कमलां कान्तां क्ष कामाक्षीं काम्यां क्षीरोदसम्भवाम् अनुग्रहप्रदां बुद्धिमनगां हरिवल्लभाम् अशोकाममृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियाम् पद्मस्ता पदमाक्षी पद्मसुंदरी पद्मोद्भवा पद्मी पद्मनाभ प्रिया पद्म दी पदिनी पद्म पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम् आह्लादजननी पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनासिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनी वसुन्धरामुदारङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं सदा सौम्यां शुभप्रधाम् नृपवेश्मगतां नन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रिताम् दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयाम् श्रीरङ्गदामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्ध विभवद् वाम त्रैलोक्य त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनी विश्वमाताः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं समतां शरण्ये त्रिकालं यो जपेत् विद्वान्षण्मासं विजितेन्द्रियः दारिद्र्यध्वंसनम् कृत्वा सर्वमाप्नोत्य यत्नतः देवी नाम पुण्यमष्टोत्तरं शतं येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः भृगुवारे सतं धीमान् पतेत् वस्तरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले दारिद्र्यमोचनं नाम स्तोत्रमम्बापरं शतं येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः भुक्त्वा तु विपुलान् भोगान् अन्ते सायुज्यमाप्नुयात् प्रातःकाले पचेन्नित्यम् सर्वदुःखोपशान्तये पतन्तु चिन्तये दीवीम् सर्वाभरणभूषिताम् इति ष्टोत्तरशतनामस्त्र संपूर्ण ओम श्री महालक्ष्मी नमः ओम श्री श्रीमात्रे नमः